आदिशङ्करः प्रबोधसुधाकरः चैप्टर् 1 देहनिन्दाप्रकरणम् श्लोक 1 नित्यानन्दैकरसं सच्चिन्मात्रं स्वयं ज्योतिः पुरुषोत्तममजनीशं वन्दे श्रीयादवाधीशम् यं वर्णयितुं साक्षात् श्रुतिरपि मूकेव मौनमाचरति सोऽस्माकं मनुजानां किं वाचां गोचरो भवति यद्यप्येवं विदितं तथापि परिभाषितो भवेदेव अध्यात्मशास्त्रसारैः हरिचिन्तनकीर्तनाभ्यासैः क्लिप्तैर्बहुभिः उपायैः अभ्यासज्ञानभक्त्याद्यैः पुंसो विना विरागं मुक्तेरधिकारिता न स्यात् वैराग्यमात्मबोधो भक्तिश्चेति त्रयं गदितं मुक्तेः साधनमादौ तत्र विरागो वितृष्णता प्रोक्ता सा चाहं ममताभ्यां प्रच्छन्ना सर्वदेहेषु तत्राहन्ता देहे ममता भार्यादिविषयेषु देहः किमात्मकोऽयं कः सम्बन्धोऽस्य वा विषयैः एवं विचार्यमाणे हन्त ममते निवर्तेते स्त्रीपुंसौ संयोगात् सम्पाते शुक्रशोणितयोः प्रविशन् जीवः शनकैः स्वकर्मणा देहमाधत्ते मातृगुरुदरधर्यां कफमूत्रपुरीशपूर्णायां जठराग्निज्वालाभिः नवमासं पच्यते जन्तुः देवात् प्रसूतिसमये शिशुस्थिरश्चीनतां यदा याति शस्त्रैर्विखण्ड्य स तदा बहिरिह निष्कास्यतेति बालात् अथवा यन्त्रच्छिद्राध्यदतु निस्सार्यते प्रबलैः प्रसवसमीरैश्च तदा यः क्लेशः सोऽप्यनिर्वाच्यः आदिव्याधिवियोगात्मीय विपत्कलहदीर्घदारिद्र्यैः जन्मान्तरम् अपि यः क्लेशः किं शक्यते वक्तुम् नरपशुविहङ्गतिर्ययोनीनां चतुरशीतिलक्षाणां कर्म निबद्धो जीवः परिभ्रमन्यातना भुङ्क्ते चरमस्तत्र नृदेहस्तत्रोज्जन्मान्वयोत्पत्तिः स्वकुलाचारविचारः श्रुतिप्रचारश्च तत्रापि आत्मानात्मविवेको नो देहस्य च विनाशिता ज्ञानम् एवं स्वति स्वमायुः प्राज्ञैरपि नीयते मिथ्या आयुः क्षणलवमात्रं न लभ्यते हेमकोटिभिः क्वापि तच्छेद्गच्छति सर्वं मृषा ततः काधिका हानिः नरदेहातिक्रमणात् प्राप्तौ पश्वादिदेहानां स्वतनोरप्यज्ञाने परमार्थस्यात्र का वार्ता सततं प्रवाह्यमानैः वृषभैरश्वैः खरैर्गजैर्महिषैः हा कष्टं क्षुत्कामैः श्रान्तैर्नो शक्यते वक्तुम् रुधिरत्रिधातुमज्जमेदो मांसास्थि संहतिर्देहः स बहिस्त्वचा विनद्वस्तस्मान्नो भक्ष्यते काकैः नासाग्रद्वदनादवा कफं मलं पायुतो विसृजन् स्वयमेवैति जगुप्सामन्तः प्रसृतं च नो वेत्ति
पथि पतितमस्थि दृष्ट्वा स्पर्शभयादन्यमार्गतो याति नोपश्यति निजदेहं चास्थि सहस्रावृतं परितः केशवाधिनकराग्रादिदमन्तः पूतिगन्धसम्पूर्णम् बहिरपि चागरुचन्दनकर्पूराद्यैः विलेपयति यत्नादस्य पिदत्ते स्वाभाविकदोषसङ्घातम् औपाधिकगुणनिवहं प्रकाशयं श्लाघते मूढः क्षतमुतन्नं देहे यदि न प्रक्षाल्यते त्रिदिनम् तत्रोत्पतन्ति बहवः कृमयो दुर्गन्धसङ्कीर्णाः यो देहः सुप्तोऽभूत् सुषुप्तशय्योपशोभिते तल्पे सम्प्रति स रज्जुकाष्ठैः नियन्त्रितः क्षिप्यते वह्नौ सिंहासनोपविष्टं दृष्ट्वा यं मुदमवापलोकोऽयं तं कालाकृष्टतनुं विलोक्य नेत्रे निमीलयति एवं विधोति मलिनो देहो यत्सत्तया चलति तं विस्मृत्य परेशं वहन्त्यहन्तामनित्येऽस्मिन् क्वात्मा सच्चिद्रूपः क्व मांसरुधिरास्ति निर्मितो देहः इति यो लज्जति धीमानितरशरीरं स किं मनुते विषयनिन्दाप्रकरणम् मूढः कुरुते विषयजकर्दम सम्मार्जनं मिथ्या दूरदृष्टवृष्टिविरसो देहो गेहं पतत्येव भार्यारूपविहीना मनसः क्षोभाय जायते पुंसाम् अत्यन्तं रूपाढ्यासा परपुरुषैर्वशीक्रियते यः कश्चित् परपुरुषो मात्रं भृत्योऽथवा भिक्षुः पश्यति हि साभिलाषं विलक्षणोदाररूपवतीम् यं कञ्चित् पुरुषवरं स्वभर्तुरतिसुन्दरं दृष्ट्वा मृगयति किं न मृगाक्षी मनसेव परस्त्रियं पुरुषः एवं सुरूपनार्या भर्ता कोपात् प्रतिक्षणं क्षीणः नो लभते सुखलेशं बलिमिव बलिभुग्बहुष्वेकः वनिता नितान्तमज्ञा स्वाज्ञामुल्लङ्घ्य वर्तते यदि सा शत्रोरप्यधिकतरा परभिलाषिण्यसौ किमुत लोको नापुत्रस्यास्तीति श्रुत्यास्य कः प्रभाषितो लोकः मुक्तिः संसरणं वा तदन्यलोकोऽथवा नाध्यः सर्वेऽपि पुत्रभाजस्तन्मुक्तौ संस्मृतिर्भवति श्रवणादयोऽप्युपाया मृषा भवेयुस्तृतीयेऽपि तत्प्राप्त्युपायसत्वाद्वितीयपक्षेऽप्यपुत्रस्य पुत्रेष्ट्याधिकयागप्रवृत्तये वेदवादोऽयम् नानाशरीरकष्टैः घनव्ययैः साध्यते पुत्रः उत्पन्नमात्रपुत्रे जीवितचिन्ता गरीयसी तस्य जीवन्नपि किं मूर्खः प्राज्ञः किं वा सुशीलभाग्भविता जारश्चौरः पिशुनः पतितो द्यूतप्रियः क्रूरः पितृमातृबन्धुघाति मनसः खेदाय जायते पुत्रः चिन्तयति तात निधनं पुत्रो
द्रव्याध्यधीशता हेतोः सर्वगुणैरुपपन्नः पुत्रः कस्यापि कुत्रचिद्भवति सोल्पायुरुग्नो वा ह्यनपत्यो वा तथापि खेदाय पुत्रात् सद्गतिरिति चेत्तदपि प्रायोस्ति युक्त्यसहम् इत्थं शरीरकष्टैर्दुःखं सम्प्रार्थ्यते मूढैः पितृमातृबन्धुभगिनी पितृव्यजामातृमुख्यानां मार्गस्थानामिव युतिरनेकयोनिभ्रमात् क्षणिकां दैवं यावद्विपुलं यावत्प्रचुरः परोपकारश्च तावत् सर्वे सुहृदो व्यत्ययतः शत्रवः सर्वे अश्नन्ति चेदनुदिनं वन्दिन इव वर्णयन्ति सन्तृप्ताः तच्छेद् वित्रदिनान्तरम् अभिनिन्दन्तः प्रकुप्यन्ति दुर्भरजठरनिमित्तं समुपार्जयितुं प्रवर्तते चित्तम् लक्षावधि बहुविद्धं तथाप्यलभ्यं कपर्दिकामात्रम् लब्धश्चेदधिकोऽर्थः पत्न्यादीनां भवेत् स्वार्थः नृपचौरतोऽप्यनर्थः तस्माद्द्रव्योद्यमो व्यर्थः अन्यायमर्थभाजं पश्यति भूपोद्वगामिनं चौरः पिशुनो व्यसनप्राप्तिं दायादानां गणः कलहम् पातकभरैः अनेकैरर्थं समुपार्जयन्ति राजानः अश्वमतङ्गजहेतोः प्रतिक्षणं नाश्यते सोऽर्थः राज्यान्तराभिगमनाद् रणभङ्गान् मन्त्रिभृत्यदोषाद्वा विषशस्त्रगुप्तघातान् मग्नाश्चिन्तार्णवे भूपाः मनोनिन्दाप्रकरणम् हसति कदाचिद्रौतिभ्रान्तं सदृशदिशो भ्रमति हृष्टं कदापि रुष्टं शिष्टं दुष्टं च निन्दति स्तौति किमपि द्वेष्टि सरोषं ह्यात्मानं श्लाघते कदाचिदपि चित्तं पिशाचमभवद्राक्षस्य तृष्णया व्याप्तम् दम्भाभिमानलोभैः कामक्रोधोरुमत्सरैश्चेतः आकृष्यते समन्ताच्छ्विभिरिव पतितास्थिवन्मार्गे तस्माच्छुद्धविरागो मनोभिलषितं त्यजेदर्थम् तदनभिलषितं कुर्यान् निर्व्यापारं ततो भवति विषयनिग्रहप्रकरणम् संसृतिपारावारे ह्यगाधविषयोदकेन सम्पूर्णे नृशरीरं मम्बुतरणं कर्मसमीरैः अतस्ततश्चलति छिद्रैर्नवभिरुपेतं जीवो नौकापतिर्महानलसः छिद्राणामनिरोधाद् जलपरिपूर्ण सततम् छिद्राणां तु निरोधात् सुखेन पारं परं याति तस्मादिन्द्रियनिग्रहं मृते न कश्चित्तरत्यनृतम् पश्यति परस्य युवति सकाममपि तन्मनोरथं कुरुते ज्ञात्वैव तदप्राप्तिं व्यर्थं
मनुजोति पापभाग्भवति पिशुनैः प्रकाममुदितां परस्य निन्दां शृणोति कर्णाभ्याम् तेन परः किं म्रियते व्यर्थं मनुजोति पापभाग्भवति अनृतं परापवादं रसना वदति प्रतिक्षणं तेन परहानिर्लब्धिः काव्यर्थं मनुजोति पापभाग्भवति विषयेन्द्रिययोर्योगे निमेपसमयेन यत् सुखं भवति विषये नष्टे दुःखं यावज्जीवं च तत्तयोर्मध्ये हेयमुपादेयं वा प्रविचार्य सुनिश्चितं तस्मात् अल्पसुखस्य त्यागाद् अनल्पदुःखं जहाति सुधीः धीवरदत्त महामिषमश्नन् वैसारिणो म्रियते तद्वद्विषयान् भुञ्जन् कलाकृष्टो नरः पतति उरगग्रस्तार्धतनुर्भेकोष्णातीह मक्षिकाः शतशः एवं गतायुरपि सन्विषयान् समुपार्यत्यन्धः मणिनिग्रहप्रकरणम् स्वीयोद्गमतो यवः सागरमुपयाति नीचमार्गेण स चेदुद्गम एव स्थिरा सती किं न याति वार्धित्वम् एवं मनः स्वहेतुं विचारयत् सुस्थिरं भवेदन्तः न बहिर्वोदेति तदा किं नात्मत्वं स्वयं याति वर्षास्वम्बः प्रचयात् कूपे गुरुनिर्झरे पयः क्षारम् ग्रीष्मेणैव तु शुष्के माधुर्यं भजति तत्राम्भः तद्वद्विषयोद्रिक्तं तमप्रधानं मनः कलुषम् तस्मिन् विरागशुष्के शनकैराविर्भवेत् सत्वम् यं विषयमपि लशित्वा धावति बाह्येन्द्रियद्वारा तस्याप्राप्तौ खिद्यति तथा यथा स्वं गतं किञ्चित् नवनगरदुर्गदुर्गमसरितः परितः परिभ्रमच्चेतः यदि नो लभते विषयं विषयन्त्रितमिव खिन्नमायाति तुम्बीफलं जलान्तर्बलादधः क्षिप्तमप्युपैत्यूर्ध्वम् तद्वन्मनः स्वरूपे निहितं यत्नाद् बहिर्याति इह वा पूर्वभवे वा स्वकर्मणैर्वार्जितं फलं यद्यत् शुभमशुभं वा तत्तद्भोगोऽप्यप्रार्थितो भवति चेतः पशुमशुभपतं प्रधावमानं निराकर्तुम् वैराग्यम् एकमुचितं गलकाष्ठं निर्मितं धात्रा निद्रावसरे यत्सुखम् एतत् किं विषयजं यस्मात् न हि चेन्द्रियप्रदेशावस्थानं चेतसो निद्रा अद्वारतुङ्गकुड्ये गृहेऽवरुद्धो यथा व्याघ्रः बहुनिर्गमप्रयत्नैः श्रान्तस्तिष्ठति पतङ्श्वसंश्च तथा सर्वेन्द्रियावरोधाद् उद्योगशतैरनिर्गमं वीक्ष्य शान्तं तिष्ठति चेतो निरुध्यमत्वं तदा याति प्राणस्पन्दनिरोधात् सत्सङ्गाद्वासनात्यागात्
हरिचरणभक्तियोगान्मनः स्ववेगं जहाति शनैः। वैराग्यप्रकरणम्। परगृहगृहिणी पुत्रद्रविणा नामागमे विनाशेव कथितौ हर्षविषादौ किं वां स्यातां क्षणं स्थातुः। दैवात् स्थितं गतं वा यं कञ्चिद्विषयमीढ्यम् अल्पं वा नो तुष्यन्न च सीदन् वीक्ष्य गृहेष्वतिथिवन्निवसेत्। ममताभिमानशून्यो विषयेषु पराङ्मुखः पुरुषः तिष्ठन्नपि निजसदने न बाध्यते कर्मभिः क्वापि। कुत्राप्यरण्यदेशे सुनीलतृणवालिकोपचिते शीतलतरुतलभूमौ सुखं शयानस्य पुरुषस्य। तरवः पत्रफलाढ्याः सुगन्धशीतानिलाः परितः कलकूजितवरविहगाः सरितो मित्राणि किं न स्युः। वैराग्यभाग्यभाजः प्रसन्नमनसो निराशस्य अप्रार्थितफलभोक्तुः पुंसो जन्मनि कृतार्थतेह स्यात्। द्रव्यं पल्लवतश्च्युतं यदि भवेत् क्वापि प्रमादत्तदा शोकायाथ तदर्पितं श्रुतवते तोषाय च श्रेयसे। स्वातन्त्र्याद्विषयाः प्रयान्ति यदमि शोकाय ते स्युश्चिरं सन्त्यक्ताः स्वयमेव चेत्सुखमयं निःश्रेयसं तन्वते। विस्मृत्यात्मनिवासमुत्कटभवाटव्यां चिरं पर्यटन् सन्तापत्रय दीर्घदावदहनज्वालावली व्याकुलः वल्गन् फल्गुषु सुप्रदीप्तनयनश्चेतः कुरंगो बलादाशापाशवशीकृतोऽपि विषयव्याघ्रैः मृषा हन्यते। आत्मसिद्धिप्रकरणम्। उत्पन्नेऽपि विरागे विना प्रबोधं सुखं न स्यात्। स भवेद् गुरूपदेशात् तस्मात् गुरुमाश्रयेत् प्रथमम्। यद्यपि जलधेरुदकं यद्यपि वा प्रेरको निलस्तत्र तदपि पिपासाकुलितः प्रतीक्षते चातको मेघम्। त्रेधा प्रतीतिरुक्ता शास्त्राद् गुरुस्तत्तथात्मनस्तत्र शास्त्रप्रतीतिरादौ यद्वन्मधुरो गुडोऽस्तीति। अग्रे गुरुप्रतीतिः दूराद् गुडदर्शनं यद्वत् आत्मप्रतीतिः अस्माद् गुडभक्षणजं सुखं यद्वत्। रसगन्धरूपशब्दस्पर्शा अन्ये पदार्थाश्च कस्मादनुभूयन्ते नो देहान्नेन्द्रियग्रामात्। मृतदेहेन्द्रियवर्गो यतो न जानाति दाहजं दुःखम्। प्राणश्चेन्निद्रायां तस्करबाधां स किं वेत्ति। मनसो यदि वा विषयस्तद्युगपत् किं न जानाति। तस्य पराधीनत्वाध्यतः प्रमादस्य कस्त्राता। गाढध्वान्तगृहान्ततः क्षितितले दीपं निधायोज्ज्वलं पञ्चच्छिद्रमधोमुखं हि कलशं तस्योपरि स्थापयेत्। तद्बाह्ये परितोऽनुरन्ध्रममलां वीणां च कस्तूरिकां सद्रत्नं व्यजनं न्यसेच्च कलशच्छिद्राध्वनिर्गच्छताम्। तेजोंशेन
पृथक् पदार्थनिवह ज्ञानं हि यज्जायते तद्रन्ध्रैः कलशेन वा किमु मृदो भाण्डेन तैलेन वा किं सूत्रेण न चैतदस्ति रुचिरं प्रत्यक्षबाधादतो दीपज्योतिर्हैकमेव शरणं देहे तथात्मा स्थितः मायासिद्धिप्रकरणम् चिन्मात्रः परमात्मा ह्यपश्यदात्मानमात्मतया अभवत् सोऽहं नाम तस्माद् आसीद्विधो मूलम् द्वेधैव भाति तस्मात् पतिश्च पत्नी च तौ भवेतां वै तस्मादयम् आकाशस्त्रिधैव परिपूर्यते सततम् सोऽयम् अपेक्षां चक्रे ततो मनुष्या अजायन्त इत्युपनिषदः प्राहुर्दयितां प्रति याज्ञवल्क्योक्त्या चिरमानन्दानुभवात् सुषुप्तिरिव काप्यवस्थाभूत् परमात्मनस्तु तस्मात् स्वप्नवदेवो स्थिता मायाम् सदसद्विलक्षणासौ परमात्मसदाश्रयानादिः सा च गुणत्रयरूपा सूते सचराचरं विश्वम् माया तावददृश्यादृश्यं कार्यं कथं जनयेत् तन्तुभिरदृश्यरूपैः पटोऽत्र दृश्यः कथं भवति स्वप्ने सुरतानुभवात् शुक्रद्रावो यथा शुभे वसने अनृतं व्रतं प्रबोधे वसनोपहतिर्भवेत् सत्याम् स्वप्ने पुरुषः सत्यो योषिदसत्या तयोर्युतिश्च मृषाम् शुक्रद्रावः सत्यस्तद्वत् प्रकृतेऽपि सम्भवति एवमदृश्या माया तत्कार्यं जगदिदं दृश्यम् माया तावदियं साध्या स्वविनाशेन हर्षदा भवति रजनीवाति दुरन्ता न लक्ष्यतेऽत्र स्वभवोऽस्याः सौदामिनीव नश्यति मुनिभिः सम्प्रक्ष्यमाणैव माया ब्रह्मोपगता विद्या जीवाश्रया प्रोक्ता चिदश्चिद्ग्रन्थिश्वेतस्तदक्षयं ज्ञेयमामोक्षात् घटमठकुण्ठैरावृतमाकाशं तत्तदाह्वयं भवति तद्वदविद्यावृतमिह चैतन्यं जीव इत्युक्तः ननु कथमावरणं स्याद् अज्ञानं ब्रह्मणो विशुद्धस्य सूर्यस्यैव तमिस्रं रात्रिभवं स्वप्रकाशस्य दिनकरकिरणोत्पन्नैः मेघैराच्छाद्यते यथा सूर्यः न खलु दिनस्य दिनत्वं तैर्विकृतैः सान्द्रसङ्घातैः अज्ञानेन तथात्मा शुद्धोऽपिच्छाद्यते सुचिरम् न परन्तु लोकसिद्धा प्राणिषु तच्चेतनाशक्तिः लिङ्गदेहादिनिरूपणप्रकरणम् स्थूलशरीरस्यान्तर्लिङ्गशरीरं च तस्यान्तः कारणमस्याप्यन्तस्ततो महाकारणं तुर्यम् स्थूलं निरूपितं प्रागधुना सूक्ष्मादितो भूमः अङ्गुष्टमात्रः पुरुषः श्रुतिरिति यत्प्राह तत्सूक्ष्मम् सूक्ष्माणि महाभूतान्यसवः पञ्चेन्द्रियाणि पञ्चैव षोडशमन्तःकरणं तत्सङ्घातो हि लिङ्गतनुः तत्कारणं स्मृतं
यत्तस्यान्तर्वासनाजालम् तस्य प्रवृत्तिहेतुः बुद्ध्याश्रयमत्र तुर्यं स्यात् तत्सारभूतबुद्धो यत्प्रतिफलितं तु शुद्धचैतन्यम् जीवः स उक्त आद्यैः योऽहमिति स्फूर्तिकृद्वपुषी चरतरतरङ्गसङ्गात् प्रतिबिम्बं भास्करस्य च चलं स्यात् अस्ति तथा चञ्चलता चैतन्ये चित्तचाञ्चल्यात् नन्वर्कप्रतिबिम्बः सलिलादिषु यः स चावभासयति किमितरपदार्थनिवहं प्रतिबिम्बोऽप्यात्मनः तद्वत् प्रतिफलितं यत्तेजः सवितुः कांस्यादिपात्रेषु तदनुप्रविष्टमन्तर्गृहम् अन्यार्थान् प्रकाशयति चित्प्रतिबिम्बः तद्वद्बुद्धिषु यो जीवतां प्राप्तः नेत्रादीन्द्रियमार्गेः बहिरर्थान् सोऽवभासयति अद्वैतप्रकरणम् तदिदं य एवमार्यो वेद ब्रह्माहमस्मीति स इदं सर्वं च स्यात् तस्य हि देवाश्च नेशते भूत्या येषां स भवत्यात्मा योऽन्यामथ देवतामुपास्ते यः अहमन्योऽसावन्यश्चेत्थं यो वेदा पशुवत्सः इत्युपनिषदा मुक्तिस्तथा श्रुतिर्भगवदुक्तिश्च ज्ञानी त्वात्मैवेयं मतिः ममेत्यत्र युक्तिरपि ऋजुवक्रं वा काष्ठं हुताश दग्धं सदग्नितां याति तत्किं हस्तग्राह्यं ऋजुवक्राकारसत्त्वेऽपि एवं य आत्मनिष्ठो ह्यात्माकारश्च जायते पुरुषः देहीव दृश्यतेऽसौ परं त्वसौ केवलो ह्यात्मा प्रतिफलति भानुरेको अनेकशरावोदकेषु यथा तद्वदसौ परमात्मा ह्येको अनेकेषु देहेषु दैवादेकशरावे भग्ने किं वा विलीयते सूर्यः प्रतिबिम्बचञ्चलत्वादर्कः किं चञ्चलो भवति स्वव्यापारं कुरुते यथैकसवितुः प्रकाशेन तद्वच्चराचरमिदं हेकात्मा सत्तया चलति येनोदकेन कदलीचम्पक जात्यादयः प्रवर्धन्ते मूलकपलाण्डुलशुनास्तेनैवैते विभिन्नरसगन्धाः एको हि सूत्रधारः काष्ठ प्रकृतिरनेकशो युगपत् स्तम्भाग्रपट्टिकायां नर्तयतीह प्रगूढतया गुडखण्डशर्कराद्या भिन्नाः स्युः विकृतयो यथैकेक्षोः केयूरकङ्कणाद्या यथैकहेम्नो भिदाश्च पृथक् एवं पृथक् स्वभावं पृथगाकारं पृथग्वृत्ति जगदुच्छावचमुच्छैः एकेनैवात्मना चलति स्कन्धधृतसिद्धमन्नं यावन्नाश्नाति मार्गगस्तावत् स्पर्शभयक्षुत्पीडे तस्मिन् भुक्ते न ते भवतः मानुषमतङ्गमहिषश्व सूकरादिष्वनुस्यूतं यः पश्यति जगदीशं स एव भुङ्क्ते द्वयानन्दम् कर्तृत्व भोक्तृत्व प्रकरणम्
यद्यत् सूर्येऽभ्युदिते स्वव्यवहारं जनः कुरुते तं न करोति विवस्वान् न कारयति तद्वदात्मापि लोहे हुतभुग्व्याप्ते लोहान्तरताढ्यमानेऽपि तस्यान्तर्गतवह्नेः किं स्यान्निर्घातजं दुःखम् निष्ठुरकुठारघातैः काष्ठे सञ्छेद्यमानेऽपि अन्तर्वर्ती वह्निः किं घातैश्चेद्यते तद्वत् भ्रूते श्रुतिरपि भूयो अनश्नन्यो अभिचाकशीत्यादि निशि वेश्मनि प्रदीपे दीप्यति चौरस्तु वित्तमपहरति ईरयति वारयति वा तं दीपः किं तथात्मापि गेहान्ते दैववशात् कस्मिंश्चित् समुदिते विपन्ने वा दीपस्तुष्यत्यथवा खिद्यति किं तद्वदात्मापि स्वप्रकाशता प्रकरणम् रविचन्द्रवह्निदीपप्रमुखाः स्वपरप्रकाशाः स्युः यद्यपि तथाप्यमीभिः प्रकाश्यते क्वापि नैवात्मा चक्षुर्द्वारैव स्यात् परमात्मना भानमेतेषाम् यद्वा तेऽपि पदार्था न ज्ञायन्ते अथ केवलालोकात् तत्राप्यक्षिद्वारा सहायभूतो न चेदात्मा नो चेत् सत्यालोके पश्यत्यन्तः कथं नार्थान् सत्यात्मन्यपि किं नो ज्ञानं तच्छेन्द्रियान्तरेण स्यात् अन्धे दृक्प्रतिबन्धे करसम्बन्धे पदार्थभानं हि जानाति येन सर्वं केन च तं वा विजानीयात् इत्युपनिषदा मुक्तिर्बध्यत आत्मात्मना तस्मात् नादानुसन्धानप्रकरणम् यावत् क्षणं क्षणार्धं स्वरूपपरिचिन्तनं क्रियते तावद्दक्षिणकर्णे त्वनाहतः श्रूयते शब्दः सिद्ध्यारम्भस्थिरता विश्रमविश्वासबीजशुद्धीनाम् उपलक्षणं हि मनसः परमं नादानुसन्धानम् भेरी मृदङ्गशङ्खाद्याहतनादे मनः क्षणं रमते किं पुनरनाहते अस्मिन् मधुमधुरे खण्डिते स्वच्छे चित्तं विषयोपरमाध्यता यथा याति नैश्चल्यम् वेणोरिव दीर्घतरस्तथा तथा श्रूयते नादः नादाभ्यन्तर्वर्ती ज्योतिः यद्वर्तते हि चिरम् तत्र मनोलीनं चेन्न पुनः संसारबन्धाय परमानन्दानुभवात् सुचिरं नादानुसन्धानात् श्रेष्ठश्चित्तलयोऽयं सत्स्वन्यलयेष्वनेकेषु मनोलयप्रकरणम् संसारतापतप्तं नानायोनिभ्रमात् परिश्रान्तम् लब्ध्वा परमानन्दं न चलति चेतः कदा क्वापि अद्वैतानन्दभरात् किमिदम् कोऽहं च कस्याहम् इति मन्थरतां यातं यदा तदा मूर्छितं चेतः चिरतरमात्मानुभवादात्माकारं प्रजायते चेतः सरिदिवसागरयाता समुद्रभावं प्रयात्युच्छैः
आत्मन्यनुप्रविष्टं चित्तं नापेक्षते पुनर्विषयान् क्षीरादुद्धृतमाज्यं यथा पुनः क्षीरतां न यातीह दृष्टौ द्रष्टरिदृश्ये यदनुस्यूतं च भानमात्रं स्यात् तत्रोपक्षीणं चेच्चित्तं तन्मूर्छितं भवति याति स्वसम्मुखत्वं दृङ्मात्रं वा यदा तदा भवति दृश्यद्रष्टृविभेदो ह्यसम्मुखेऽस्मिन्न तद्भवति एकस्मिन् दृङ्मात्रे त्रेधा द्रष्ट्रादिकं हि समुदेति त्रिविधे तस्मिन् लीने दृङ्मात्रं शिष्यते पश्चात् दर्पणतः प्राक् पश्चादस्ति मुखं प्रतिमुखं तदा भाति आदर्शेऽपि च नष्टे मुखमस्ति मुखे तथैवात्मा प्रबोधप्रकरणम् माधुर्यं गुडपिण्डे यत्तत्तस्यांशकेणुमात्रेऽपि एवं न पृथग्भावो गुडत्वमधुरत्वयोरस्ति अथवा न भिन्नभावः कर्पूरामोदयोरेवम् आत्मस्वरूपमनसां पुंसां जगदात्मतां याति यद्भावानुभवः स्यान् निद्रादौ जागरस्यान्ते अन्तः स चेत् स्थिरः स्याल् लभते हि तदा द्वयानन्दम् अतिगम्भीरे पारे ज्ञानचिदानन्दसागरे स्फारे कर्मसमीरणतरला जीवतरङ्गावलिः स्फुरति करतरकरैः प्रदीप्तेऽभ्युदिते चैतन्यतिग्मांशौ स्फुरति मृषैव समन्तादनेकविध जीवमृगतृष्णाम् अन्तरदृष्टे यस्मिन् जगदिदम् आरात् परिस्फुरति दृष्टे यस्मिन् सकृदपि विलीयते क्वाप्यसद्रूपम् बाह्याभ्यन्तरपूर्णः परमानन्दार्णवे निमग्नो यः चिरमाप्लुत इव कलशो महाह्रदे जन्नुतनयायाः पूर्णात् पूर्णतरे परात् परतरेऽप्यज्ञातपारे हरौ संवित्स्फारसुधार्णवे विरहिते वीचीतरङ्गाधिभिः भास्वत्कोटिविकसितोज्ज्वलदिग् आकाशप्रकाशे परे स्वानन्दैकरसे निमग्नमनसां न त्वं न चाहं जगत् द्विधा भक्तिप्रकरणम् चित्ते सत्त्वोत्पत्तौ तटिदिव बोधोदयो भवति तर्ह्येव स स्थिरः स्याद् यदि चित्तं शुद्धिमुपयाति शुध्यति हि नान्तरात्मा कृष्णपदाम्भोजभक्तिमृते वसनमिव क्षारोदैः भक्त्या प्रक्षाल्यते चेतः यद्वत्समलादर्शे सुचिरं भस्मादिना शुद्धे प्रतिफलति वक्त्रमुच्चैः शुद्धे चित्ते तथा ज्ञानम् जानन्तु तत्र बीजं हरिभक्त्या ज्ञानिनो ये स्युः मूर्तं चैवामूर्तं द्वे येव ब्रह्मणो रूपे इत्युपनिषत्तयोर्वा द्वौ भक्तो भगवदुपदिष्टौ क्लेशादक्लेशाद्वा मुक्तिः स्याद् एतयोर्मध्ये स्थूला सूक्ष्मा चेति द्वेधा हरिभक्तिरुद्दिष्टा प्रारम्भे स्थूला स्यात् सूक्ष्मा तस्याः सकाशाच्च
स्वाश्रमधर्माचरणम् कृष्णप्रतिमार्चनोत्सवो नित्यम् विविधोपचारकरणैः हरिदासैः सङ्गमः शश्वत् कृष्णकथासंश्रवणे महोत्सवः सत्यवादश्च परयुवतौ द्रविणे वा परापवादे पराङ्मुखता ग्राम्यकथासूद्वेगः सुतीर्थगमनेषु तात्पर्यम् यदुपतिकथावियोगे व्यर्थम् गतमायुः इति चिन्ता एवं कुर्वति भक्तिम् कृष्णकथानुग्रहोत्पन्ना समुदेति सूक्ष्मभक्तिर्यस्य हरिरन्तरा विशति स्मृतिसत्पुराणवाक्यैः यथा श्रुतायां हरेर्मूर्तौ मानसपूजाभ्यासो विजननिवसेऽपि तात्पर्यम् सत्यं समस्तजन्तुषु कृष्णस्यावस्थितेर्ज्ञानम् अद्रोहो भूतगणे ततस्तु भूतानुकम्पा स्यात् प्रमितयदृच्छालाभे सन्तुष्टिर्दारपुत्रादौ ममताशून्यत्वमतो निरहङ्कारत्वमक्रोधः मृदुभाषिता प्रसादो निजनिन्दायां स्तुतौ समता समदुःखशीतोष्णद्वन्द्वसहिष्णुत्वमापदो न भयम् निद्राहारविहारेष्वनादरः सङ्गराहित्यम् वचने चानवकाशः कृष्णस्मरेण शाश्वती शान्तिः केनापि गीयमाने हरिगीते वेणुनादेवा आनन्दाविर्भावो युगपत् स्याद्दृष्ट सात्विकोद्रेकः तस्मिन् अनुभवति मनः प्रगृह्यमाणं परात्मसुखम् स्थिरतां याते तस्मिन् याति मदोन्मत्तदन्तिदशाम् जनुषु भगवद्भावं भगवति भूतानि पश्यति क्रमशः एतादृशी यदा चेत् तदैव हरिदसवर्यः स्यात् ध्यानविधिप्रकरणम् यमुनातटनिकटस्थितवृन्दावनकानने महारम्ये कल्पद्रुमतलभूमौ चरणोपरि स्थाप्य तिष्ठन्तं धननीलं स्वतेजसा भासयन्तमिह विश्वम् पीताम्बरपरिधानं चन्दनकर्पूरलिप्तसर्वाङ्गम् आकर्णपूर्णनेत्रं कुण्डलयुगमण्डितश्रवणम् मन्दस्मितमुखकमलं सुकौस्तुभोदारमणिहारम् वलयाङ्गुलीयकाध्यानुज्ज्वलयन्तम् स्वलङ्कारान् गलविलुलितवनमालम् स्वतेजसा पास्तकलिकालम् गुञ्जारवालिकलितम् गुञ्जापुजान्विते शिरसि भुञ्जानं सह गोपैः कुञ्जान्तरवर्तिनं हरिं स्मरत मन्दारपुष्पवासित मन्दानिलसेवितं परानन्दम् मन्दाकिनीयुतपदं नमत महानन्ददं महापुरुषम् सुरभिकृतदिग्वलयं सुरभिशतैरावृतं सदा परितः सुरभीतिक्षपणमहासुरभीमं यादवं नमत कन्दर्पकोटिसुभगं वाञ्छितफलदं दयार्णवं कृष्णम् त्यक्त्वा कमन्यविषयं नेत्रयुगं द्रष्टुमुत्सहते पुण्यतमामतिसुरसां मनोभिरामां हरेः कथां त्यक्त्वा श्रोतुं श्रवणद्वन्द्वं ग्राम्यं कथमादरं भवति
दौर्भाग्यमिन्द्रियाणां कृष्णे विषये हि शाश्वतिके क्षणिकेषु पापकरणेष्वपि सज्जन्ते यदन्यविषयेषु सुगुणनिर्गुणयोरैक्यप्रकरणम् श्रुतिभिः महापुराणैः सगुणगुणातीतयोरैक्यम् यत्प्रोक्तं गूढतया तदहं वक्ष्येति विशदार्थम् भूतेष्वन्तर्यामी ज्ञानमयः सच्चिदानन्दः प्रकृतेः परः परात्मा यदुकुलतिलकः स एवायम् ननु सगुणो दृश्यतनुः तथैकदेशाधिवासश्च स कथं भवेत् परात्मा प्राकृतवद्रागरोषयुतः इतरे दृश्यपदार्था लक्ष्यन्तेनेन चक्षुषा सर्वे भगवाननया दृष्ट्या न लक्ष्यते ज्ञानदृग्गम्यः यद्विश्वरूपदर्शनसमये पार्थाय दत्तवान् भगवान् दिव्यं चक्षुः तस्माददृश्यत युज्यते नृहरौ साक्षाद्यथैकदेशे वर्तुलमुपलभ्यते रवेर्बिम्बम् विश्वं प्रकाशयति तत्सर्वैः सर्वत्र दृश्यते युगपत् यद्यपि साकारोऽयं तथैकदेशी विभाति यदुनाथः सर्वगतः सर्वात्मा तथाप्ययं सच्चिदानन्दः एको भगवान् रेमे युगपद्गोपीष्वनेकासु अथवा विदेहजनकश्रुतदेव भूदेवयोर्हरिर्युगपत् अथवा कृष्णाकारं स्वचमुं दुर्योधनोपश्यत् तस्माद्व्यापक आत्मा भगवान् हरिरीश्वरः कृष्णः वक्षसि यदा जघान श्रीवत्सः श्रीपतेः स किं द्वेष्यः भक्तानामसुराणाम् अन्येषां वा फलं सदृशम् तस्मान्न कोऽपि शत्रुर्नो मित्रं नाप्युदासीनः नृहरिः सन्मार्गस्थः सफलः शाखीव यदुनाथः लोहशलाकनिवहैः स्पर्शाश्मनि भिद्यमानेऽपि स्वर्णत्वमेति लौहं द्वेषादपि विद्विषां तथा प्राप्तिः नन्वात्मनः सकाशादुत्पन्ना जीवसन्ततिश्चेयम् जगतः प्रियतर आत्मा तत्प्रकृते नैव सम्भवति वत्साहरणावसरे पृथग्भ्यो रूपवासनाभूषान् हरिरजमोहं कर्तुं स वत्सगोपान् विनिर्ममे स्वस्मात् अग्नेर्यथा स्फुलिङ्गाः क्षुद्रास्तु व्युच्चरन्तीति श्रुत्यर्थं दर्शयितुं स्वतनोरतनोत्सजीवसन्दोहम् यमुनातीरनिकुञ्जे कदाचिदपि वत्सकांश्च चारयति कृष्णे तथार्थगोपेषु च वरगोष्ठेषु चारयत्स्वारात् वत्सं निरीक्ष्य दूराद्गावः स्नेहेन सम्भ्रान्ताः तदभिमुखं धावन्त्यः प्रययुः गोपैश्च दुर्वाराः प्रस्त्रभरेण भूयः श्रुतस्तनाः प्राप्य पूर्ववद्वत्सान् पृथुरसनया लिहन्त्यस्तर्णकवत्यः प्रपाययन् प्रमुदा गोप अपि निजबालाञ्जगृहुः मूर्धानमाघ्राय इत्थमलौकिककलाभस्तेषां
तत्र क्षणं ववृधे गोपा वत्साश्चान्या पूर्वं कृष्णात्मका ह्यभवन् तेनात्मनः प्रियत्वं दर्शितमेतेषु कृष्णेन प्रेयः पुत्राद्वित्तात् प्रेयोऽन्यस्माच्च सर्वस्मात् अन्तरतरं यदात्मेति उपनिषदः सत्यताभिहिता नन्वुच्छावच भूतेष्वात्मा सम एव वर्तथेथ हरिः दुर्योधनेऽर्जुनेव तरतमभावं कथं नु गतवान् सः बधिरान्धपङ्गुमुखा दीर्घाः खर्वाः स्वरूपाश्च सर्वे विधिना दृष्टाः स वत्स गोपाश्चतुर्भुजास्तेन भूतसमत्वं नृहरेः समो हि मशकेन नागेन लोकैः समस्त्रिभिर्वेति उपनिषदा भाषितः साक्षात् आत्मा तावदभोक्ता तथैव ननु वासुदेवश्चेत् नानाकैतवयत्नैः पररमणीभिः कथं रमते सुन्दरमभिनवरूपं कृष्णं दृष्ट्वा विमोहिता गोप्यः तम् अभिलषन्त्यो मनसा कामाद् विरहव्यथां प्रापुः गच्छन्त्यस्तिष्ठन्त्यो गृहकृत्यपराश्च भुञ्जानाः कृष्णं विनान्यविषयं समक्षमपि जातु नाविन्दन् दुःसह विरहभ्रान्त्या स्वपतिं ददृशुस्तरून्नांश्च पशून् हरिरयमिति सुप्रीताः सरभसमालिङ्गयां चक्रुः कापि च कृष्णायन्ति कस्याश्चित् पूतनायन्त्याः अपि वस्तनमिति साक्षाद्व्यासो नारायणः प्राह तस्मान् निज निजदयितान् कृष्णाकारान् वृजस्त्रियो वीक्ष्य स्वपरनृपतिपत्नी नामान्तर्यामी हरिः साक्षात् परमार्थतो विचारे गुणतन्मधुरत्वदृष्टान्तात् नश्वरमपि नरदेहं परमात्माकारतां याति किं पुनरनन्तशक्तेः लीलावपुरीश्वरस्येह कर्माण्यलौकिकानि स्वमायया विदधतो नृहरेः मृद्भक्षणेन कुपितां विकसितवदनां स्वमातरं वक्त्रे विश्वमदर्शयद् अखिलं किं पुनरथ विश्वरूपोऽसौ अनुग्रहिकप्रकरणम् विषविषमस्तनयुगलं पाययितुं पूतना गृहं प्राप्ता तस्याः पृथुभाग्याया आसीत् कृष्णार्पणो देहः अनयत् पृथुतरशकटं निजनिकटं वा कृतापराधमपि कण्ठाश्लेषविशेषादवदीद् बाल्ये सुरं कृष्णः यमलार्जुनौ तरु उन्मूल्योलूखलगतश्चिरं खिन्नौ रिङ्गन्नङ्गणभूमौ स्वमालयं प्रापयन् नृहरिः नित्यं त्रिदशद्वेषी येन च मृत्योर्वशीकृतः केशी काकः कोऽपि वराको बकोऽप्यशोकं गतो लोकम् गोपी गोपानां निकरमहि पीडयन्तमतिवेगात् अनघमघासुरमकरोत् पृथुतरमुरगेश्वरं भगवान् पीत्वारण्यहुताशनमसह्य तत्तेजसो हेतोः
दग्धान् मुग्धान् अकिलान् अञ्जुगोप गोपान् कृपासिन्धुः पातु गोकुलमाकुलमशनितटिद्वर्षणैः कृष्णः असहाय एकहस्ते गोवर्धनमुद्दधारोच्चैः वासोलोभाकलितं धावद्रजकं शिलातलैर्हत्वा विस्मृत्य तदपराधं विकुण्ठवासोऽर्पितस्तस्मै त्रेधा वक्रशरीरमतिलम्बोष्टीं स्खलद्वपुर्वचनात् स्रक्चन्दनपरितोषात् कुब्जा मृग्ज्वान नामकरोत् निहतः पपातहरिणा हरिचरणाग्रेण कुवलयापीडः तुङ्गोन्मत्तमतङ्गः पतङ्गवद्दीपकस्याग्रे युद्धमिषात्सह रङ्गे श्रीरङ्गेनाङ्गसङ्गमं प्राप्य मुशिष्टकचाणूराख्यौ ययतुर्निःश्रेयसं सपदि देहकृतादपराधद्वैकुण्ठोत्कण्ठितान्तरात्मानम् यदुवरकुलावतंसः कंसं विध्वंसयामास हरिसन्दर्शनयोगात् पृथुरणतीर्थे निमज्जते तस्मै भगवान्नु प्रदादाय सद्यश्चैध्याय सायुज्यम् मीनादिभिरवतारैः निहताः सुरविद्विषो बहवः नीतास्ते निजरूपं तत्र च मोक्षस्य का वार्ता ये यदुनन्दन निहतास्ते तु न भूयः पुनर्भवं प्रापुः तस्मादवताराणमन्तर्यामी प्रवर्तकः कृष्णः ब्रह्माण्डानि बहूनि पङ्कजभवान् प्रत्यण्डमत्यद्भुतान् गोपान् वत्सयुतान् दर्शयदजं विष्णून शेषांश्च यः शम्भुर्यच्चरणोदकं स्वशिरसा धत्ते च मूर्तित्रयात् कृष्णो वै पृथगस्थि कोऽप्यविकृतः सच्चिन्मयो नीलिमा कृपापात्रं यस्य त्रिपुररिपुरम्भोजवसतिः सुता जह्नोः पूता चरणनखनिर्णेजनजलम् प्रदानं वा यस्य त्रिभुवनपतित्वं विभुरपि निदानं सोऽस्माकं जयति कुलदेवो यदुपतिः मायाहस्तेऽर्पयित्वा भरणकृतिकृते मोहमूलोद्भवं माम् मातः कृष्णाभिदाने चिरसमयमुदासीनभावं गतासि कारुण्यैकाधिवासे सकृदपि वदनं नेक्षसे त्वं मदीयम् तत्सर्वज्ञे न कर्तुं प्रभवसि भवति किं नु मूलस्य शान्तिम् उदासीनः स्तब्धः सततमगुणः सङ्गरहितो भवांस्तातः कातः परमिह भवेज्जीवनगतिः अकस्मादस्माकं यदि न कुरुते स्नेहमततत् वसस्वस्यीयान्तर्विमलजठरेऽस्मिन् पुनरपि लोकाधीशे त्वयीशे किमिति भवभवा वेदना स्वाश्रितानां सङ्कोचः पङ्कजानां किमिह समुदिते मण्डले चण्डरश्मेः भोगः पूर्वार्जितानां भवति भुवि नृणां कर्मणां चेदवश्यम् तन्मे दृष्टैः नृपुष्ट्रैः ननुदनुजनृपैः ऊर्जितं निर्जितं ते नित्यानन्दसुधानिधेरधिगतः सन्नीलमेघः सथा
मौत्कण्ठ्यप्रबलप्रभञ्जनभरैः आकर्षितो वर्षति विज्ञानानृतम् अद्भुतं निजवचो धाराभिरारादिदम् चेतश्चातकचेन्न वाञ्छति मृषा क्रान्तोऽसि सुप्तोऽसि किम् चेतश्चञ्चलतां विहाय पुरतः सन्धाय कोटिद्वयम् तत्रैकत्र निधेहि सर्वविषयानन्यत्र च श्रीपतिम् विश्रान्तिः हितमप्यहो क्वनु त्वयोर्मध्ये तदालोच्यताम् युक्त्या वानुभवेन यत्र परमानन्दश्च सत्सेव्यताम् पुत्रान् पौत्रमतस्त्रियो अन्ययुवतिर्वित्तन्यथो अन्यद्धनम् भोज्यादिष्वपि तारतम्यवशतो नालं समुत्कण्ठया नेतादृग्यदुनायके समुदिते चेतस्यनन्ते विभौ सान्द्रानन्दसुधार्णवे विहरति स्वैरं यतो निर्भयम् काम्योपासनयार्थयन्त्यनुदिनं किञ्चित् फलं सेप्सितम् किञ्चित् स्वर्गमथापवर्गम् अपरैः योगादियज्ञादिभिः अस्माकं यदुनन्दनाघ्रियुगलध्यानावधानार्थिनां किं लोकेन दमेन किं नृपतिना स्वर्गापवर्गैश्च किम् आश्रितमात्रं पुरुषं स्वाभिमुखं कर्षति श्रीशः लोहमपि चुम्बुकाश्मा सम्मुखमात्रं जडं यद्वत् अयं मुत्तयो मदमो जात्या रूपेण सम्पदा वयसा श्लाघ्यो श्लाघ्यो वेत्थं न वेत्ति भगवान् अनुग्रहावसरे अन्तस्थभावभोक्ता ततोऽन्तरात्मा महामेघः कधिरश्चम्पक इव वा प्रवर्षणं किं विचारयति यद्यपि सर्वत्र समस्तथापि नृहरिस्तथाप्येते भक्ताः परमानन्दे रमन्ति सदयावलोकेन सुतराम् अनन्यशरणाः क्षीराध्याहारमन्तरा यद्वत् केवलया स्नेहदृशा कच्छपतनयाः प्रजीवन्ति यद्यपि गगनं शून्यं तथापि जलदामृतां श्रूपेण चातकचकोरनाम्नोः दृढभावात् पूरयत्याशाम् तद्वद्रजतां पुंसां दृग्वाङ्मनसामगोचरोऽपि हरिः कृपया फलत्यकस्मात् सत्यानन्दामृतेन विपुलेन इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ प्रबोधसुधाकरः समाप्तः क्षमा प्रार्थना यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायणो हरिः विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमा आदिशङ्करः प्रबोधसुधाकरः चैप्टर् 1 देहनिन्दाप्रकरणम् श्लोका 1 नित्यानन्दैकरसं सच्चिन्मात्रं स्वयं ज्योतिः पुरुषोत्तममजनीशं वन्दे श्रीयादवाधीशम् यं वर्णयितुं साक्षात्
श्रुतिरपि मूकेव मौनमाचरति सोऽस्माकं मनुजानां किं वाचां गोचरो भवति यद्यप्येवं विदितं तथापि परिभाषितो भवेदेव अध्यात्मशास्त्रसारैः हरिचिन्तनकीर्तनाभ्यासैः क्लिप्तैर्बहुभिः उपायैः अभ्यासज्ञानभक्त्याद्यैः पुंसो विना विरागं मुक्तेरधिकारिता न स्यात् वैराग्यमात्मबोधो भक्तिश्चेति त्रयं गदितम् मुक्तेः साधनमादौ तत्र विरागो वितृष्णता प्रोक्ता सा चाहं ममताभ्यां प्रच्छन्ना सर्वदेहेषु तत्राहन्ता देहे ममता भार्यादिविषयेषु देहः किमात्मकोऽयं कः सम्बन्धोऽस्य वा विषयैः एवं विचार्यमाणे हन्त ममते निवर्तेते स्त्रीपुंसौ संयोगात् सम्पाते शुक्रशोणितयोः प्रविशन् जीवः शनकैः स्वकर्मणा देहमाधत्ते मातृगुरूदरधर्यां कफमूत्रपुरीशपूर्णायां जठराग्निज्वालाभिः नवमासं पच्यते जन्तुः देवात् प्रसूतिसमये शिशुस्थिरश्चीनतां यदा याति शस्त्रैर्विखण्ड्य स तदा बहिरिह निष्कास्यतेति बालात् अथवा यन्त्रच्छिद्राध्यदतु निस्सार्यते प्रबलैः प्रसवसमीरैश्च तदा यः क्लेशः सोऽप्यनिर्वाच्यः आदिव्याधिवियोगात्मीय विपत्कलहदीर्घदारिद्र्यैः जन्मान्तरम् अपि यः क्लेशः किं शक्यते वक्तुम् नरपशुविहङ्गतिर्ययोनीनां चतुरशीतिलक्षाणाम् कर्म निबद्धो जीवः परिभ्रमन्यातना भुङ्क्ते चरमस्तत्र नृदेहस्तत्रोज्जन्मान्वयोत्पत्तिः स्वकुलाचारविचारः श्रुतिप्रचारश्च तत्रापि आत्मानात्मविवेको नो देहस्य च विनाशिता ज्ञानम् एवं स्वति स्वमायुः प्राज्ञैरपि नीयते मिथ्या आयुः क्षणलवमात्रं न लभ्यते हेमकोटिभिः क्वापि तच्छेद्गच्छति सर्वं मृषा ततः काधिका हानिः नरदेहातिक्रमणात् प्राप्तौ पश्वादिदेहानां स्वतनोरप्यज्ञाने परमार्थस्यात्र का वार्ता सततं प्रवाह्यमानैः वृषभैरश्वैः खरैर्गजैर्महिषैः हा कष्टं क्षुत्कामैः श्रान्तैर्नो शक्यते वक्तुम् रुधिरत्रिधातुमज्जमेदो मांसास्थि संहतिर्देहः स बहिस्त्वचा विनद्वस्तस्मान्नो भक्ष्यते काकैः नासाग्रद्वदनादवा कफं मलं पायुतो विसृजन् स्वयमेवैति जगुप्सामन्तः प्रसृतं च नो वेत्ति पतितमस्थि दृष्ट्वा स्पर्शभयादन्यमार्गतो याति नोपश्यति निजदेहं चास्थि सह